नमो नमः। षष्ठकक्ष्यायाः रुचिरा इति पाठपुस्तकस्य अनुशिक्षणे स्वागतम्। द्वितीयः पाठः। पाठस्य नाम अस्ति आकारान्तस्त्रीलिङ्गः। अस्मिन् भागे स्त्रीलिङ्गसर्वनामशब्दाः इति विषयं पठामः। प्रथमपाठे पुंलिङ्गसर्वनामशब्दाः इति विषयः पठितः। दूरस्थवस्तुसूचनाय सः तौ ते इति, समीपस्थवस्तुसूचनाय एषः एतौ एते, प्रश्नवाचकाः कः कौ के इति पुंलिङ्गसर्वनामशब्दाः सन्ति। अधुना स्त्रीलिङ्गे के सर्वनामशब्दाः सन्ति इति पठामः। एषा एते एताः, सा ते ताः, का के काः। अधुना एकैकं पश्यामः। एषा दोला, एषा का, एषा दोला। एषा इति समीपवस्तुसूचकः स्त्रीलिङ्गसर्वनामशब्दः अस्ति, एकवचनरूपम् अस्ति। दोला इति स्त्रीलिङ्गशब्दस्य एकवचनरूपम् अस्ति। का इति प्रश्नवाचकः अस्ति, स्त्रीलिङ्गसर्वनामशब्दस्य एकवचनरूपम् अस्ति। एतानि वाक्यानि पश्यन्तु। एषा माला, एषा बालिका, एषा चटका, एषा घटिका, एषा महिला, एषा अजा, एषा चालिका, एषा लता। अत्र बालिका, दोला, चटका इत्यादीनि भिन्नानि नामपदानि सन्ति। एषा इति पदं सर्वत्र समानम् अस्ति, अतः एषा इति सर्वनामपदम् अस्ति। एषा इत्युक्ते दिस् इति अर्थः। एषा इति स्त्रीलिङ्गसर्वनामपदस्य एकवचनम् अस्ति। अधुना द्विवचनं पठामः। एते दोले स्तः, एते के स्तः, एते दोले स्तः। पश्यन्तु, एते इति समीपवस्तुसूचकस्त्रीलिङ्गसर्वनामशब्दस्य द्विवचनम् अस्ति। दोले इति आकारान्तस्त्रीलिङ्गशब्दस्य द्विवचनम् अस्ति। के इति प्रश्नवाचकस्त्रीलिङ्गसर्वनामशब्दस्य द्विवचनम् अस्ति। एतादृशान् अन्यान् अपि शब्दान् पश्यामः। एते माले, एते बालिके, एते चटके, एते घटिके, एते महिले, एते अजे, एते पिपीलिके, एते लते। अधुना बहुवचनं पठामः। एताः दोलाः सन्ति, एताः काः सन्ति, एताः दोलाः सन्ति। एताः इति समीपवस्तुसूचकः शब्दः अस्ति। स्त्रीलिङ्गशब्दस्य बहुवचनम् अस्ति। दोलाः इति स्त्रीलिङ्गशब्दस्य बहुवचनम् अस्ति। काः इति स्त्रीलिङ्गसर्वनामशब्दस्य बहुवचनम् अस्ति, प्रश्नवाचकः अस्ति। एतानि वाक्यानि पश्यन्तु। एताः मालाः, एताः बालिकाः, एताः चटकाः, एताः घटिकाः, एताः महिलाः, एताः अजाः, एताः पिपीलिकाः, एताः लताः। अवधानेन पश्यन्तु। एषा दोला अस्ति, एषा का अस्ति, एषा दोला अस्ति। एते दोले स्तः, एते के स्तः, एते दोले स्तः। एताः दोलाः सन्ति, एताः काः सन्ति, एताः दोलाः सन्ति। समीपवस्तुसूचनार्थम् एषा एते एताः इति शब्दानाम् उपयोगः भवति। एषा इति एकवचने, एते इति द्विवचने, एताः इति बहुवचने। एते शब्दाः स्त्रीलिङ्गशब्दैः सह प्रयुक्ताः भवन्ति। दूरस्थवस्तुसूचनार्थं के शब्दाः सन्ति? सा, ते,
ताः। अधुना वाक्यप्रयोगं कुर्मः। सा अजा, सा का अस्ति? सा अजा अस्ति। सा घटिका, सा का अस्ति? सा घटिका अस्ति। ते अजे, ते के स्तः? ते अजे स्तः। ताः अजाः, ताः काः सन्ति? ताः अजाः सन्ति। दूरस्थवस्तुसूचनार्थं सा, ते, ताः इति शब्दानाम् उपयोगः भवति। सा इति एकवचने, ते इति द्विवचने, ताः इति बहुवचने। एते शब्दाः स्त्रीलिङ्गशब्दैः सह प्रयुक्ताः भवन्ति। ध्यानेन स्मरन्तु। का, के, काः इति शब्दाः सन्ति किल? एते अपि स्त्रीलिङ्गसर्वनामशब्दाः। एते प्रश्नवाचकाः सन्ति। का इति एकवचने, के इति द्विवचने, काः इति बहुवचने। एते स्त्रीलिङ्गशब्दैः सह उपयुज्यन्ते। आगच्छन्तु वाक्यप्रयोगं कुर्मः। एषा का नदी? एषा गङ्गा नदी। का गायिका? एषा गायिका। के पुष्पमाले? ते पुष्पमाले। के गायतः? गायिके गायतः। काः क्रीडन्ति? बालिकाः क्रीडन्ति। शृण्वन्तु, पुनः वदामि। समीपस्थवस्तूनां कृते एषा, एते, एताः। दूरस्थवस्तूनां कृते सा, ते, ताः। प्रश्नकरणार्थं का, के, काः इति सर्वनामशब्दाः भवन्ति। एते स्त्रीलिङ्गशब्दैः सह उपयुज्यन्ते। ध्यानेन पश्यन्तु। पुंलिङ्गे एषः, एतौ, एते। स्त्रीलिङ्गे एषा, एते, एताः इति रूपाणि समीपवस्तुज्ञानार्थं सन्ति। तत्र पुंलिङ्गस्य बहुवचने एते इति अस्ति। स्त्रीलिङ्गस्य द्विवचने अपि एते इति अस्ति। परन्तु वचनं न समानं, वचनं भिन्नं भिन्नम् अस्ति। पुंलिङ्गे सः, तौ, ते इति। स्त्रीलिङ्गे सा, ते, ताः इति रूपाणि दूरवस्तुज्ञानार्थं भवन्ति। तत्र पुंलिङ्गस्य बहुवचने ते इति अस्ति। स्त्रीलिङ्गस्य द्विवचने अपि ते इति अस्ति। परन्तु वचनं न समानं, वचनं भिन्नं भिन्नम् अस्ति। एवमेव कः, कौ, के इति प्रश्नवाचकसर्वनामशब्दाः पुंलिङ्गे सन्ति। का, के, काः इति प्रश्नवाचकसर्वनामशब्दाः स्त्रीलिङ्गे प्रयुक्ताः भवन्ति। तत्र अपि पुंलिङ्गस्य बहुवचने के इति अस्ति। तथा स्त्रीलिङ्गस्य द्विवचने अपि के इति समानता दृश्यते। परन्तु वचनं तु भिन्नं भिन्नम् अस्ति। वचने समानता नास्ति। एते इति पुंलिङ्गसर्वनामशब्दस्य बहुवचनम् अस्ति। उदाहरणार्थं एते के, एते पुरुषाः। एते इति स्त्रीलिङ्गसर्वनामशब्दस्य द्विवचनम् अपि अस्ति। यथा एते के, एते महिले। अत्र सन्दर्भं दृष्ट्वा एते इत्यस्य अर्थः ज्ञातव्यः। ते इति पुंलिङ्गसर्वनामशब्दस्य बहुवचनम् अस्ति। उदाहरणार्थं ते के, ते पुरुषाः। ते इति स्त्रीलिङ्गसर्वनामशब्दस्य द्विवचनम् अपि अस्ति। यथा ते के, ते महिले। अत्र सन्दर्भं दृष्ट्वा ते इत्यस्य अर्थः ज्ञातव्यः। अस्मिन् पाठे पठिताः अंशाः स्त्रीलिङ्गसर्वनामशब्दाः। एषा, एते, एताः। सा, ते, ताः। का, के, काः। स्त्रीलिङ्गशब्दाः बालिका, बालिके, बालिकाः इत्यादयः। क्रियापदानि अस्ति, स्तः, सन्ति इति। एतावता द्वितीयपाठान्तर्गतः स्त्रीलिङ्गसर्वनामशब्दाः इति विषयः पठितः। पाठस्य वाचनं विवरणम् इति भागे पुनः मिलामः। धन्यवादः।